ॐ गिरिजावदनाम्भोज विभाकरमिभानम् प्रभूततूलवातूलम् द्वैमातुरमहं भजे। विरिञ्चि वैकुण्ठ भवादिदेवाः यस्य प्रसादाधिगमाय नित्यम् ध्यायन्ति गायन्ति समर्चयन्ति तं चित्सभेशं शरणं व्रजामि। प्राकाशशाङ्कप्रतिमाननाद्यम् नाकाधिराजार्चितपादपद्मम् पतञ्जलिव्याघ्रपदीड्यमानम् श्रीचित्सभेशं पतञ्जलिव्याघ्रपदीड्यमानम् श्रीचित्सभेशं सततं भजामि। दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम्। न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्मकम् नैव भोः। कथम् नु मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम्। सदा योगिध्येयम् सततममराराधितपदम् सदा भक्ताग्राणाम् शुभदमनिशम् सज्जननुतम् श्रुतम् भक्त्यादेव प्रवणगुरुशुक्रादिमुनिभिः सभाईशम् वन्दे शिवमशुभविद्रावणचणम्। यदीयाख्यास्त्वेकम् शिव इति जगन् मङ्गलकरम् सकृत्प्रोक्तम् सर्वम् विदळयितुमीष्टेऽघनिचयम् तमीशम् ब्रह्मादित्रयगणसम् सेवितपदम् सभाधीशम् वन्दे शिवमशुभविद्रावणचणम्। प्रपन्नभक्तवाञ्छितप्रदानकल्पभूरुहम् पितामहादिनिर्जरावली सुगीतवैभवम् दधीचि कण्वगौतमादियोगिवर्यसेवितम् सभापतिम् चिदाकृतिम् नमामि दुःखहारिणम्। यदज्ञया सुरेश्वरास्तु सावधानमानसाः स्वकीयकार्यसाधका विभान्ति सादराधिकाः तमीश्वरम् हरम् षडूर्मि षड्विकारदूरगम् सभापतिम् चिदाकृतिम् नमामि दुःखहारिणम्। कामशासनमाश्रितार्तिनिवारणैकधुरन्धरम् पाकशासनपूर्वलेखगणैः समर्चितपादुकम् व्याघ्रपादफणीश्वरादिमुनीशसङ्घनिषेवितम् चित्सभेशमहर्निशम् हृदि भावयामि कृपाकरम्। ஜனனமூன்றச் செய்த பாதகமொழிக்கு முன் சென்ற குலமெழுமூன்றையும் சிவபுரத்துய்க்குமையாயிரம் கரிகளொடு செப்பருங் கபிலை கோடி வினவு சுபலட்சண மிகுந்த கன்னிகை கோடி வேண்டிய பயனுதவுமேன் மேதகும் சாலைக்கு ராமமாயிரம் உதவல் விருதடமீரைந்து கோடி கனகமகமாயிரம் கோடி புரி பயனகதி பெற விரும்பினுமே கருதியுள் அன்பொடு கூவிளஞ்சாத்தியே கசிந்தவற்கெய்துமென்றாய் தினமும் திருநாம அர்ச்சனைகள் செய்து மூவாயிரவர் வாழ் சிவசிதம்பரவாச சிவகாமி யுமனேஜ ஜெகதீச நடராஜனே.